नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णम् उदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवा चैव किमकुर्वत सञ्जय कार्पण्यदोषोपास्वभावः पृच्छामि त्वं धर्मसम्मूढचेत यस्येस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वं प्रपन्नम्। श्री भगवानुवाच अशोष्यानन्वशोषत्वं प्रज्ञावादं च भाषसे गतासूनागतासूं च नानुशोचन्ति पन्डिता न त्वेवाहं जातुनासं न त्वं नेमे जनारिभः न चैव न भविष्यामः सर्वे वर्मतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरा प्राप्ते धीरस्तत्र न मुह्यते। मात्रा स्पशास्तु कौन्तेय शीतोष्णा सुखदुःखदा आगमापायिनो अनित्यास्तां स्थितिक्षस्व भारत न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्या शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराय विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्नन्ति शस्त्राणि नैनं दाहति पावकः न चैनं क्लेदयन्त्यापो न शोषयते मार्तः जातस्य हि ध्रुवं मृत्युध्रुवं जन्मामृतस्य च तस्मादपरिहार्यर्थेन त्वं शोषितुमर्हसि। देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोषितुमर्हसि। नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमपि अस्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिः एकेह कुर्नन्दन बहुशाखायी अनन्ताश्च बुद्धयो व्यवसायेन भोगैश्वर्यप्रसक्तानां तायपहृतचेतसां व्यवसायात्मिका बुद्धिः समादौ न विद्यते। त्रैगुण्यविषया वेद निष्त्रैगुण्यो भव अर्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान्। यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः विषया विनिवर्तन्ते निराहारस्य देहिनः रसवेद्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। ध्यायतो विषयान् पुंसा सङ्गास्तेषु उपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो अभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। यद्यदाचरति श्रेष्ठस्तत्तद्देवतरो जनः स यत्प्रमाणं कुरुते लोकास्तदनुवर्तते। रागद्वेषा विमुक्तैश्च विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति। श्री भगवानुवाच काम एषा क्रोध एषा रजोगुणा समुद्बाहा माहा शृणो महापाप्मा विद्धि एनमिह वैरिणम्। श्री भगवानुवाच हरि बोल।